ॐ विष्णु, ॐ विष्णु, ॐ विष्णु। हरि ओम। ॐ विष्णु विष्णु। श्रीमद्भगवतो महाविष्णुरात्मान शतपरामणि श्रीसीतावाराहकल्पे पदुन्दर अष्टापदमे खलु प्रथम चरणे भाद्रपद भाद्रखण्डे जम्बूद्वीपे महाराष्ट्रदेशे नासिक क्षेत्रे त्र्यम्बकेश्वर तीर्थे मोक्षदाहिनी गोदावरी तट अर्जुनेश्वराश्रम मध्यदिने चतुर्दशी कृष्णपक्षे विशाखा नक्षत्रादिगण्डयोग शकनीकरण चतुष्पाद शनिवारः कार्तिकमाह मार्गशीर्षमाह वृश्चिक चन्द्रराशि वृश्चिक सूर्यराशि अनिरुत्तरास्थिते चन्द्ररास्थिते शिशिर राजस्थानेषु सदसं ग्रहगण विशेषाणां विशिष्ट पुनीततः यजमानस्य गोत्रनामुच्चारः। बोलना है, मम यजमानस्य आत्मनः। बोलना, मम यजमानस्य मालिनी काले कोकनष्टा गोत्र उदपन्नोऽहं, कश्यप गोत्र उदपन्नोऽहं, तथा च मम अस्माकं।